अस्य श्रीरामसहस्रनाम महामन्त्रस्य भगवान् ईश्वर ऋषिः अनुष्टुप् छन्द श्रीरामो देवता गुणबृन्निर्गुणो महानदिशक्तिः सच्चिदानन्दैति कीलकं श्रीराम प्रत्यर्थे जपे विनियोगः ध्यानं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये स्तोत्रं राजीवलोचन श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रपराथैकप्रयोजनः विश्वामित्रप्रियो दान्तशत्रुजिच्छत्रुतापनः सर्वज्ञः सर्वदेवादिशरण्यो वालिमर्दनः ज्ञानभाव्यो परिच्छेद्यो वाग्मी सत्यप्रतिष्ठुचिः ज्ञानगम्यो दृढप्रज्ञः खरध्वंसी प्रतापवान् द्युतिमानात्मवान् वीरो जितक्रोधोरिमर्दनः विश्वरूपो विशालाक्ष प्रभु परिपिणो दृढः ईश खड्गधर श्रीमान् कौसलेयो नसूयकः विपुलांसो महोरस्कः परमेष्ठिपरायणः सत्यव्रतः सत्यसङ्गो गुरुः परमधार्मिकः लोकज्ञो लोकबन्धिश्च लोकात्मा लोककृत्वरः अनादिर्भगवान् सेव्योच्युतमायो रघुत्वः रामो दयाकरो वक्ष सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरपीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षिः कोदण्डी सर्वज्ञः सर्वकोविदः कवित्सुग्रीववरदः सर्वपुण्यादिकप्रदः भव्यो षट्वर्गो महोदरुघनाशनः सुकीर्तिम् आदिपुरुषः कान्तः पुण्यकृताङ्गमः अकल्मषश्चतुर्बाहुस्सर्वावासो दुरासदः स्मृतभाष्ये निवृत्तात्मा स्मृतिमान् वीर्यमान् प्रभुः धीरोदात्तो घनश्यामः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयः शूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रमकरो वरणी शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्ज्ञेयं पूर्णः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अभिवन्द्यो महाकायो विश्वकर्मा विशारदः विनीतात्मा वीतरागस्तपस्वी शोजनेश्वरः कल्याणप्रकृतिकल्पः सर्वेशः सर्वकामदः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः ब्राजिष्णुस्सहनो भोक्ता सत्यवादी बहुश्रुतः सुखदकारणं कर्ता भवबन्धविमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःखविमोक्षकृतः विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वकृतः नित्यो नियतकल्याणः सीताशोकविनाशकृतः काकुत्स्थपुण्डरीकाक्षो विश्वामित्रुभयापहः मारीचमथनो रामो विराधवदपण्डितः दुःस्वप्ननाशनो रम्यकिरीटी तिदृशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्त्वस्वरूपी तत्त्वज्ञस्तत्त्ववादी सुविक्रमः भूतात्मा भूतकृत्स्वामी कालज्ञानी महावटुः अनिर्विन्नो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रशत्रुघ्नः केशवस्थाणुरीश्वरः भूतादिशम्भुरादित्यस्थविष्टः शाश्वतो ध्रुवः कवची कुण्डली चक्री खड्गी भक्तजनप्रियः अमृत्युजन्मरहितः सर्वजित्सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वानिर्गुणसागरः समस्तमात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विश्वक्सेनो महातपा
लोकाध्यक्षो महामायुरमृतो वेदवित्तमः सहिष्णुः सद्गतिशास्ता विश्वयोनिर्महाद्युतिः अतीन्द्र ऊर्जितप्रांशुरूपेन्द्रो वामनो बली धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः हंसो मरीचिर्गोविन्दो रत्नगर्भो महामतिः व्यासोवाचस्पतिः सर्वदर्पितासुरमर्दनः जानकीवल्लभः पूज्यप्रकटप्रीतिवर्धनः सम्भवोतीन्द्रियो वैद्यो निर्देशो जाम्बवत्प्रभुः मदनो मथनो व्यापी विश्वरूपो निरञ्जनः नारायणो ग्रणीसाधुर्जटायुप्रीतिवर्धनः नैकरूपो जगन्नाथः सुरकार्यहितस्वभूः जितक्रोधो जितारातिप्लवगाधिपराच्युतः वसुदस्तु भुजो नैकमायो भव्यप्रमोदनः चण्डांशुसिद्धिदकल्पः शरणागतवत्सलः अगतो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपधृत वसिष्ठो ग्रामणी श्रीमाननुकूलप्रियं वदः अतुलसात्विको धीरः शरासनविशारदः ज्येष्ठो सर्वगुणोपेतः शक्तिमान् ताटकाण्टकः वैकुण्ठप्राणिनां प्राणः कमठः कमलापतिः गोवर्धनधरो मत्स्यरूपः कारुण्यसागरः कुम्भकर्णप्रभेता च गोपीगोपालसंवृतः मायाविव्यापनो व्यापी रेणुकेन बलापहः पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकचरितो भर्तार्कुजः श्रीधरः सद्गतिर्लोकसाक्षी नारायणो भुजः मनोवेगी मनोरूपी पूर्णपुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजोधरो धराधारः शतुर्मूर्तिर्महानिधिः चाणूरमर्दनो दिव्यशान्तो भर्तवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गप्रजागरः लोकगर्भशेषशायी क्षीराब्धिनिलयोनलः आत्मध्येन गभीरात्मा सहस्राक्षसहस्रपात् अमृतांशुर्महागर्भो निवृत्तविषयस्पृहः त्रिकालज्ञो मुदिसाक्षी वैहायसगतिकृती पर्जन्यकुमुदो भूतावासः कमललोचनः श्रीवत्सवक्षः श्रीवासवीरः लक्ष्मणध्वजः लोकाभिरामलोकारिमर्दनः सेवकप्रियः सनातननमो मेघश्यामलो राक्षसान्तकृतः दिव्यायुधधर श्रीमान् अप्रमेयो जितेन्द्रियः भूदेववन्द्यो जनकप्रियकृत्प्रपितामहः उत्तमस्तात्विकसत्यधर्मस्त्रिविक्रमः सुवृतस्सुलभसूक्ष्मस्सुघोषस्सुगतसुखीः दामोदरोच्युतः शाङ्गी वामनो मधुराधिपः देवकीनन्दनशौरी शूरकैटभमर्दनः सप्ततालप्रभेता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालकल्याणदकविः संवत्सरो ऋतुपक्ष अयनो दिवसो यः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधनः सर्वलोकपूज्यो निरामयः रसोरसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखातिको विद्याराशिपरमगोचरः शेषो विशेषो विगतकल्मषो रघुनायकः वर्णश्रेष्ठो वर्णवाह्यो वर्ण्यो वर्ण्यकुलोज्ज्वलः कर्मसाक्षमनश्रेष्ठदेवदेवसुखप्रदः देवादिदेवो देवर्षिर्देवासुरनमस्कृतः सर्वदेवमयः शक्रशाङ्गपाणिरघुत्तमः मनोबुद्धिरहङ्कारप्रकृतिः व्ययः अहल्यापावनस्वामी पितृभक्तो वरप्रदः न्यायो न्यायेन श्रीमान्नयो नगधरो ध्रुवः लक्ष्मीविश्वम्भरा भर्ता देवेन्द्रो बलिमर्दनः वाडारिमर्दनो यजमानुत्तमो मुनिसेवयः देवाग्रणीशिवध्यानतत्परः परमं परः सामगेयप्रियो क्रूरपुण्यकीर्तिसुलोचनः पुण्यपुण्यादिकपूर्वपूर्णपूरयिता रविः जटिलकल्मषध्वान्तप्रभञ्जनविभावसुः अव्यक्तलक्ष्मणो व्यक्तदशासुधुपकेसरी कलानिधि कलानाथो कमलानन्दवर्धनः जय जटारिः सर्वादिशमनो भवभञ्जनः
मडङ्कलिष्णुरचरो लोचिष्णुर्विक्रमोत्तमः आशु शब्दपति शब्दा गोचरो रञ्जनो रघुः निःशब्दप्रणमो माली स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्वसहस्रपात् सनातनतमश्रग्विपेशलो जमिनाङ्गवरः शक्तिमान् शङ्खबृन्नाथः गदा पद्मर्थाङ्गभृत निरीहो निर्विकल्पश्च चित्रूपोचितसत्त्वसः शताननसहस्राक्षशतमूर्तिर्घनप्रदः हृत्पुण्डरीकशयनो कठिनो द्रव एव च उग्रो ग्रहपतिः श्रीमान् समर्थो नर्धनाशनः अधर्मशत्रुरक्षोभ्नः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धनुर्धेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुविक्रमः शिवपूजार्तश्चैव भवानी प्रियकृत्वशी नरो नारायणश्यामः कपर्दी नीललोहितः रुद्रपशुपतिस्ताडः सर्वाद्वासो विजेश्वरः मातामहो मातरिश्वा विरिञ्जो विष्टरश्रवाः अक्षोभ्यः सर्वभूतानां चण्डां सत्यपराक्रमः वालकिल्यो महाकल्पः कल्पवृक्षः कलाधरः निधागस्तपनो मूघश्नक्ष्णपरबलापहृत कबन्धमथनो दिव्यकम्बृग्रीव शिवप्रियः शङ्खो नीलसुनिष्पन्नः सुरभिशिशिरात्मकः असंस्पृष्टो तिथिशूरपरार्तिपापनाशनः वसुश्रवकविवाहो प्रतपाविश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्दो महाद्युतिः पवित्रपादपापाणिर्मणिपूरो नभोगतिः उत्तारणो दुष्कृतिः दुर्धर्षो दुस्सहो भयः अमृतेशो मृतवपुर्धर्मी धर्मकृपाकरः भर्गो विवस्वानादित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयस्तदसन्मयः नक्षत्रमाली नागेशस्वाधिष्ठानशनाश्रयः चतुर्वर्गफलो वर्गी शक्तित्रयफलं निधिः निधानगर्भो निर्व्याजा निरीशो याचमर्दनः श्रीवल्लभः शिवारम्भः शान्तिर्भद्रसमञ्जसः भूषयो भूतकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थो कालज्ञानी महावटुः परार्थवृत्तिरशरो विविक्तश्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वेद्यो वैद्यो वियद्गुप्ता सर्वामरमुनीश्वरः सुरेन्द्रकरणं कर्म कर्म कृत्कर्मिदोक्षजः धैर्यो क्रतुर्यो धात्री च सङ्कल्पैश्वर्वरीपतिः परमार्थकुरुवृन्दसचिदर्शतवत्सलः विष्णुर्जिष्णुर्विभुर्यज्ञो यज्ञेशो यज्ञपालकः प्रभविष्णुश्रुशिश्रुश्च लोकात्मा लोकपावनः केशः केशिः काव्यकविकारणकारणं काव्यकर्ता गणाश्रेष्ठः वासुदेवः पुरुषस्तुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विश्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्ष कृष्णसूर्यसुरार्चितः नारसिंहो ऋषिकेशनक्रदं शौनकायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो ऋषिकेशो धाता दामोदरप्रभुः त्रिविक्रमस्त्रिलोकेश ब्रह्मेश प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्यकीर्तिधृतस्मृतिः कारुण्यं करुणो व्यासः पापः शान्तिवर्धनः सन्न्यासीशास्त्रतत्त्वज्ञः मन्दराद्रिनिकेतनः बदरीनिलये शान्ततपस्वी वैद्युतप्रदः भूतावासो गुहावासः श्रीनिवासः श्रियपतिः तपोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तिर्पुराणज्ञ पुण्यदप्रीतिवर्धनः शङ्की चक्री गदी शाङ्गी वाङ्गदी मुसलीहली किरीटी कुण्डली हारी मेखली कवची ध्वजे योद्धा जुता महावीरः शत्रुजित् शत्रुतापनः शास्ता शास्त्रकरः शास्त्रं सततं शङ्करस्तुतः
सारथि सात्विक स्वामी सामवेदप्रिय समः पवनसंहत शक्तिर्सम्पूर्णाङ्ग समृद्धिमान् स्वर्गद कामद श्रीद कीर्तिदो कीर्तिनाशनः मोक्षद पुण्डरीकाक्ष श्रीराब्धिकृतकेतनः सर्वात्मा सर्वलोकेश प्रेरक पापनाशनः सर्वव्यापी जगन्नाथ सर्वलोकमहेश्वरः सर्गस्थित्यन्तकृतेव सर्वलोकसुखावहः अक्षय शाश्वतोऽनन्तस्य वृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो विनञ्जनः सर्वोपाधिविनिर्मुक्तः सर्वात्मा सव्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा सनातनः अचरो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्योमितभाषिणः अजानुबाहुः सुमुखः सिंहः स्कन्दो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजस्तु दीप्तिमान् कालात्मा भगवान् कालचक्रप्रवर्तकः नारायण परञ्ज्योतिः परमात्मा सनातनः विश्वशिग् विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसुविक्षान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वश्रीमादाश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताश्रयस्थितः अभ्यन्तरन्त्यतमसच्चेतां नारायणः परः अनादिनिधनसृष्टा प्रजापतिपतिर्हरिः नारसिंहो ऋषिकेशः सर्वात्मा सर्वदृग्वशी जगतस्तुष्टुतश्चैव प्रभुर्नेता सनातनः कर्ता दाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्धा विश्वात्मा विष्णुविश्वदृग्व्ययः पुराणपुरुषसृष्टा सहस्राक्ष सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परञ्ज्योतिः पराधानः पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वहरिश्चानुरुग्रसाक्षी प्रजापतिः हिरण्यगर्भसहिता लोककृल्लोककृद्विभुः रामः श्रीमान् महाविष्णुर्जिष्णुर्देवहितावहः तत्त्वात्मा तारकं ब्रह्मा शाश्वतः सर्वसिद्धितः अकारवाच्यो भगवान् श्रीपतिर्हुपतिर्हुमान् सर्वलोकेश्वरः श्रीमान् सर्वयज्ञफलप्रदः स्वामी सुशीलः सुलभः शरण्यः सर्वशक्तिमान् नित्यसम्पूर्णकामश्च नैसर्गिकसुखोत्सुखी कृपापीयूषजलधिः शरण्यः सर्वदेहिनां श्रीमान्नारायण स्वामी जगतां पतिरीश्वरः श्रीशरण्यो भूतानां संश्रुताभीष्टदायकः अनन्तश्रीपतिरामो गुणवृन्निर्गुणो महान् इति श्रीरामसहस्रनामस्तोत्रं सम्पूर्णम्।